श्री विष्णु सहस्रनाम स्तोत्र। ओम नमो भगवते वासुदेवाय। ओम विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृद भूतभृद भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणु भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्वस्था स्थविष्ठ स्थवीरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्ष प्रतदर्णः प्रभुतश्रीककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञ कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्धः सिद्धिद सर्वाद्दिरच्युतः वृषाकपीरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुम्नाः सत्यः समात्मा संमीतः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रु विश्वयोनिः शुचिश्रवः अमृतः शाश्वतः स्थाणु प्ररारो रोहो महातपः सर्वज्ञः सर्वविद्भानु विश्वसेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविदः कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्द्रष्टश्चतुर्भुजः भ्राजिष्णु भोजनं भोक्ता सहिष्णु जगदादिदच अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुर्मोघः सुचिरुज्जितः अतीन्द्रः संग्रहः सग्रो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्वितीयः अनिर्देश्य वपुः श्रीमान् मेयात्मा महात्रिधृक महेशवासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दां पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सूतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मुर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिष स्रग्वी वाचस्पतिरुधारधिः अग्रणी ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात आवर्तनो निवृत्तात्मा संवृत्तः संप्रमर्दनः अह संवर्तको बहिर्नीलो धरणीधरः सुप्रसादः प्रसानात्मा विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्ट पृचिच्छः सिद्धार्थ सिद्ध संकल्पः सिद्धितः सिद्ध साधनः रुषा हि वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रुपः शिपिविष्ठ प्रकाशनः ओजस्तेजोत्तिधिरः प्रकाशात्मा प्रतापनः रुद्धः स्पष्टक्षरो मन्त्रश्च चन्द्रांशु भास्करद्युतिः अमृतांशु भवोद्भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगातिकृत्युगावर्तो नैकमायो महाशनः अदृश्यव्यक्तरूपश्च सहस्रजिदन्तजित इष्टो विशिष्ट शिष्टेठः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महिर्धरः
अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपामनिधिरधिष्ठान मनम प्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानु रादिदेवः पुरन्दरः अशोकस्थारणस्थारः शूरः शौरी जर्नेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोर्विन्दाक्षः पद्मगर्भः शरीरभृत महद्विरुद्धो रुद्धात्मा मोक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समन्तिजयः विक्षरो रोहितो मार्गो हेतुर्दामोदरसः महीधरो महाभागो वेगवान् मिताशनः उद्धवः शोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परब्धि परमस्पष्टस्तु स्पष्टः पुष्टः सुभेक्षणः रामो विरामो वीरजो मार्गो नेयो नयोन्नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविभुक्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजं व्ययम् अर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्थविष्ठो भूरधर्मयुको महामतः नक्षत्रनेमिर्नक्षत्रीक्षमः श्यामः समीहनः यज्ञ इज्जो महेशज्ज क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुक्तमम सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृतः मनोहरो जितक्रोध वीरबाहुवृदारणः स्थापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप धर्मकुद्धर्मी सतसत्क्षरं क्षरम् अविज्ञाता सहस्रांशु विधाता कृतलक्षणः गभस्ति नेमिः सत्वस सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृतगुरुः उत्तरो गोपति गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृतभोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोमृतपः सोमः पुरुजित् पुरुसप्तमः विनयोजयः सत्यसन्धो दाशार्यः सात्वतां पतिः जीवो विनयताक्षी मुकुन्दो मितविक्रमः अम्भो निधिरत्नात्मा महोदधीशयन्तकः अजो महात्मस्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रीदशाध्यक्षो महाशृङ्गः कृतान्तकृतो महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः वेदाः स्वाङ्गोजितः कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः कुक्षराक्षो महामनः भगवान् भगहा नन्दी वनमाली हलायुधः आदित्य ज्योतिरादित्यः सहिष्णुग्रति सत्तमः सुधन्वा खण्ड परशु द्रारुणो द्रविण प्रदः दिवस्पृक सर्वदृगवासो वाचस्पतिरयो त्रिसामा सामगः साम निर्वाणं भेषजं भिषक संन्यासपृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभांग शान्तिधः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपति गोप्ता वृषभाक्षो वृषप्रियः अनिवृत्ति निवृतात्मा संक्षेप्ता क्षेमकृच्छिपः श्रीवत्सा वक्षः श्रीवासः श्रीपतिः श्रीमतां वरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमालोकत्रयाश्रयः स्वक्ष स्वङ्घ शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्ति छिन्न संशयः उदीर्ण सर्वतः शूरनिशः शाश्वत स्थिरः भूषयो भूषणो भूति विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो मीतविक्रमः कालनेमि निहाविरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः
कामिकांथ कृता गमः अनिर्देश वपु विष्णु व्रीनो नंतो धनंजयः ब्राह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद ब्राह्मण्यो ब्रह्मी ब्राह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तवप्रियः स्तोत्रं स्तुतिः स्तोत्रारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्ति तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुम्ना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुया मुनः भूतावासो वासुदेवः सर्वासु नीलयोन्नलः दर्पः दर्पदो दृप्तो दुर्धरोथा पराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिर्व्यक्तः शतमूर्ति शताननः एको नैकः सबकः किं यत् तत्पदमनुत्तम लोकबन्धु लोकनाथो मातवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचन्दनाङ्गदी वीरः विषमः शून्यो धृताशिरच्चलच्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहु चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विदेकपात समावर्तो निवृतात्मा दुर्जय दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसारंघ स्तुतन्तु स्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्धवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारुद्रो महागर्तो महाभूतो महानिधिः मुकुन्दः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोद्धोदुम्बरो स्वस्थः चालुरान्ध्र निषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिर्नघोचिन्त्यो भयकृतभयनाशनः अनुगृहत कृशः स्थूलो गुणभृन्नी गुणो महान् अद्भुतः स्वधृतः स्वास्यः प्रागवंशवंशवर्धनः भारभृतकथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः श्रामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्यवान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्हः प्रियकृतप्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिहृतभुग्विभुः रविविरोचनः सूर्यः सविता रविलोचनः अनन्तो भूतभूगभोक्ता सुखदो नैकचोग्रजः अनिर्विघ्न सदामर्षि लोकधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिधः स्वस्ति कृतस्वस्ति स्वस्ति भुक स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रम्योजितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरिकरः अक्रूरः पेशलो दक्षो दक्षिणक्षमिनाम्बरः विदवत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दृशकृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽन्त श्रीजितमन्युभ्रयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिभ्रुभ्रुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिभीमो भीमपराक्रमः आधारनीलयो धाता पुष्पहासः प्रजागरः हृद्वघः सत्पथाचारः प्राणधः प्रणवः प्रणः प्रमाणं प्राणनीलयः प्राणभृत प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भुभुर्व स्वस्थरुस्थारः सपिता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः
यज्ञभृद यज्ञकृत यज्ञी यज्ञभुग यज्ञसाधनः यज्ञान्तकृत यज्ञभूय मन्नमन्नाद एव च आत्मयोनिः स्वयजातो वैखानः सामगायनः देवकीनन्दनः श्रेष्ठा क्षितिजः पापनाशनः शङ्करभुन्दकी चक्री शाङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वहरणायुधः ॐ नम इति।